स एव परमेश्वरः भवति। गायत्र्यादिपद गायत्र्यादिपदेभ्यः गायत्र्यादिपदेन स एव परमेश्वरः स एव परमेश्वरः सूच्यते, न तु गायत्र्यादि छन्दांसि। तत्र गायत्री इति छन्दो विधानानि इति चेत् इति प्रायशः गायत्र्या इव, तत्र अन्येषां छन्दानाम् अत्र नास्ति प्रसङ्गः, गायत्री मात्रस्यैव अत्र प्रसङ्गः वर्तते। अतो निजैकांश समाप्त सकलप्रपञ्चं दिवि दीप्यमानं ज्योतिः परं ज्योतिः परमेश्वर इति निर्णयः इति ज्योतिरधिकरणम्। तथा द्युसम्बन्धप्रत्यभिज्ञानात् ज्योतिरप्यादित्यमण्डलस्थितो हि हिरण्यगर्भः आदित्यमण्डलस्थितो हिरण्यगर्भः इत्येव सिद्ध्येत इति आशङ्क्याः अनेन लिङ्गेन। सर्वभूतपादत्वलिङ्गेन गायत्र्या इव सहस्रशीर्षत्वादिविशिष्टस्य पुरुषसूक्तिप्रतिपाद्यपुरुषस्यापि परमेश्वरत्वं सिद्ध्यति। तो यथा गायत्री छन्दस्य प्रतिपाद्यः परमेश्वरः सिद्ध्यति, तथैव सहर्षशीर्षा इत्यादि विशिष्टस्य पुरुषसूक्तप्रतिपादस्य पुरुषस्यापि परमेश्वरत्वं सिद्ध्यति। तस्मात् विराड जायत इत्यादेः। तथा लोकान् कल्पयन्नित्यन्तस्य पुरुषसूक्तान्तर्गत सन्दर्भस्य परमेश्वर सृष्ट ब्रह्मांडोदरजात हिरण्यगर्भ विषयत्वेपि तत्पूर्वोत्तर संदर्भयोः सूक्त विषयतया प्राधान्येन परमेश्वरत्व प्रतिपादकत्वोपपत्तेः। विस्तरेण च एतद् अध्यायान्त्यादिकरणे अध्यायस्य अन्त्यादिकरणे अध्यायस्य अन्त्यादिकरणे इदानीं वक्ष्यमाण अन्त्यादिकरणे समर्थयिष्यते। विश्वाभूतानि इति तैत्तिरीयपाठः। पादोस्य विश्वाभूतानि इति तैत्तिरीयपाठः अधिकरणार्थमुपसंहरति। अत एव दिवि इति श्रुत्यनुसारेण सामीप्ये सप्तमी। द्युशब्दो वा अत्र परस्वर्गरूपादि स्थानरूपः इति ज्योतिरधिकरणम्। अग्रे नवनिमालायां ज्योतिरधिकरणम् अन्येभ्यः सर्वेभ्यः कथं व्याख्यातम् इति सर्वेषां मतान्तराणां संक्षेपः वर्तते। द्वित्राः अत्र श्रीकण्ठमते पूर्वं निखिल भुवननायकस्य उमापतेः परब्रह्मणः आदित्यमण्डलास्पदत्वम् इति उक्तम्। तस्यैव इह अधिकरणे आनन्तर्यमुपपद्यते, स्थानान्तरम् उपपद्यते ज्योतिश्चरणाभिधानात्। विषयवाक्यसमानमेव। अत्र सकललोकव्याप्तता दिवि श्रूयमाण परज्योतिपरमेश्वरो वा अन्यो वा इति संशये द्युशब्दस्य आकाशवाचित्वात् आकाशवरति सूय एव ज्योतिशब्दिता इति पूर्वपक्षः। आकाश एव अंतःपुरुषे ज्योतिरिति पुरुषान्तरवर्तित्वाभिधानात् जाठराग्निः ज्योतिशब्दित इति अपरः। इत्येव द्विधा पूर्वपक्षोत्थितिः इति विशेषः। सिद्धान्तः किं? पूर्वपक्षः उत्तरपक्षः। सिद्धान्तः पादोस्य सर्वा भूतानि विश्वभूतानाम् अस्य ज्योतिष एव आकाशत्वाभिधानात् परच्छिन्नयोः जाठराग्निसूर्ययोः तदसंभवात् च ज्योतिशब्दप्रतिपाद्य परमेश्वर एव अत्र ज्योति इति शब्दस्य तात्पर्यम्।
रामानुजमते इदम् अविवरणस्य विषयवाक्यसन्देह पूर्वपक्षसिद्धान्तिक भगवत्पादीयान् मतात् न पृथक् प्रपञ्चते। शाङ्करमते यद् वर्तते तदैव रामानुजाचार्येण अपि स्वीकृतम्। आनन्दतीर्थमते तु इदमेकसूत्रम् एकमेवाधिकरणम्। तो येभ्यः सम्पूर्णम् अधिकरणं ज्योतिरधिकरणं ज्योतिषशरणाविधानात् एक एव स्वीक्रियते। अत एव येषाम् अधिकरणे वैषम्यं वर्तते। इंद्रप्राणादि अधिकरणम्। तो भगवत्सवित्रमण्डले साक्षादुपास्यतया निर्दिष्टस्य परमेश्वरस्य तस्मिन् अधिकरणे विश्वात्मकत्वम् उक्तम्। तदात्मकता तदन्येषाम् उपास्यत्वं नान्यथा इति प्रतिपादत् अन्येषाम् उपास्यत्वं नान्यथा इति प्रतिपादयितुम् इदम् अधिकरणम् आरभ्यते। अग्रेपि सर्वान्ते विवक्ष्यति ब्रह्मदृष्टिरुत्कर्षात्। इहापि परमेश्वरदृष्टिरुत्कर्षात्। तत्र प्राण आकाशः गायत्री इत्यादि दृष्टिः, तत्र हिरण्यगर्भदृष्टिः, इतरदेवतादृष्टिः, मंडलांतरवर्ती पुरुषे कश्चित् देवताविशेषदृष्टिः, तत्सर्वम् एतावता व्यावर्तितम्। प्राणस्तथानुगमात् अस्य कौशीतकी उपनिषदि विषयः श्रूयते प्राणोऽस्मि प्राज्ञात्मा तं ममायुरमृतम् इत्युपास्व इति इन्द्रवचनं विषयः। विषयो विषयश्चैव। इदानीं प्राणस्तथानुगमात् इत्यस्य एकैकं कृत्वा सर्वेषां विवरणं क्रियते। विषयो विषयश्चैव। विषयः किम्? प्राणोऽस्मि प्राज्ञात्मा तं ममायुः अमृतम् इत्युपास्व इति इन्द्रवचनं विषय। अत्र सन्देहः किं भवति? अत्र उपासना विषयत्वेन प्राणशब्दसामानाधिकरणेन अधिकरण्येन निर्दिष्ट इन्द्रो वा परमेश्वरो वा इति संशयः। प्राण ममायुः अमृतम् इत्युपास्व प्राज्ञात्मा प्राणोऽस्मि प्राज्ञात्मा तं ममायुरमृतम् अमृतमित्युपास्व इन्द्रस्य वचनम्। अत्र इन्द्रः उपास्यः। इन्द्रः यस्य यः इन्द्रस्य आत्मा अमृतरूप आत्मा स वा उपास्यः इति भवति संशयः। इह प्राणोऽस्मि प्राज्ञात्मा तं मां प्राणशब्दस्य साक्षादिन्द्रेण सामानाधिकरण्यम् अवगम्यते। अहं यः प्राणात्मा अमृतः तम् उपास्व। तो तत्र इन्द्र इति ये अन्येषां बिडौजा पाकशासनः वार्तगणः किं भवति गोत्रभित् तुराशाट् एतेषाम् एभ्यः पदेभ्यः निर्दिष्टः इन्द्रः अत्रुपास्य न भवति, किन्तु इन्द्रः प्राणाभिमानी। इन्द्रः यः इन्द्रः अहं प्राणात्मा इति आत्मानं ज्ञापयति, स च प्राणः अमृतात्मकः तम् उपास्व इति एतावता सिद्ध्यति। प्राणशब्दस्य साक्षात् इन्द्रेण सामानाधिकरण्यम् अवगम्यते। तत्र प्राणाभिमानी इन्द्रः इति अन्यत्रापि अधिकरणान्तरेषु प्रसिद्धम्। अन्तस्तद्धर्मोपदेशात् इत्यादि अधिकरणेन संगतिं दर्शयन् उत्तराधिकरणम् अवतारयति भगवत्सवित्रमण्डलम्। अच्छा, इन्द्रस्य समानाधिकरण्यं कथं भवति इति स्पष्टं जातम्। मामुपास्व इति तद्विषय एव उपासनाविधिः श्रूयते। तद्विषय प्राणविषयः। तस्य प्राणत्वं वृष्टिद्वारा सकलरक्षकत्वाद् उपपद्यते। तस्य इन्द्रस्य प्राणात्मा यः इन्द्रः तस्य उपास्यत्वं सकलोपास्यत्वं च परमेश्वर्यवत्वात् उपपन्नम्। तो सकलोपास्यत्वं सर्वेषां तत्र प्राणसमानाधिकरण्यं प्राणे भवति। इन्द्रस्य तत्र इन्द्रस्यैव समानाधिकरणत्वम्।
तथा हि श्रुतिः इंद्रो राजा जगतो य ईशा इत्यादि तस्माद् इंद्रः इंद्र एव उपास्यतया निर्दिश्यत इति पूर्वः पक्षः। सिद्धान्तः परमेश्वरः कुतः आनंद जरा मृत तत्र आनंद इति पदं मूले श्रुतिः अस्मिन् न वर्तते आगच्छति वा इह प्राणोऽस्मि प्राज्ञात्मा तं माम् उपास्व। तो तत्र आनंद इति पदम् आनंद जरा अमृत प्रज्ञात्मादीनां तत्र अमृतत्वे अमृतत्वं यदल्पं तन्मर्त्यम् इति रीत्या यदल्पम् अर्थात् आनन्त्यम् आनन्द एव तत्र वर्तते प्राणः आनंद एव आनंद रूपेण अमृत रूपेण और सगरोपास्ति सर्वम् आहत्य तत्सर्वं परमेश्वर परम ऐश्वर्यत्वात् उपपन्नो सकलोपास्यत्वं तथा ही श्रुति इंद्रो राजा जगतो य ईश तस्मात् इंद्र एव उपास्यतया निर्दिश्यत इति पूर्वः पक्षः। सिद्धान्तः परमेश्वरः आनंद जरा मृत प्राज्ञात्मादीनां तदसाधारणधर्माणाम् अस्मिन् प्राणशब्द निर्दिष्टे अनुगमात् एष प्राण एष प्राज्ञात्मा आनंदो अजरो अमृत इति। इंद्रो राजा इति श्रुतौ इंद्र शब्दः ईश्वर विषयः प्रकरणात् अवगम्यते। तो एवं आशंकाम् उत्थाप्य तस्य आशंकायाः परिहारः क्रियते न वक्तुरात्मोपदेशादिति चेत् अध्यात्मभूमा हि अस्मिन्। वक्तुः आत्मसंबन्धो तत्र वक्तुः आत्मोपदेशात् तन्न इन्द्रः न तत्र आत्मा एव न तु इन्द्रः परमेश्वरः चेत् अध्यात्मसम्बन्धभूमायि अस्मिन्नस्य विवरणं स्वावविष्यति। किञ्चित् अस्य शिवार्कमणिदीपिका प्रासङ्गिकाधिकरणानि परित्यज्य प्रासङ्गिकारणधिकरण ज्योतिरधिकरणे ये यानि कानि च सूत्राणि अन्तर्भावितानि तानि परित्यज्य अन्तस्तद्धर्मोपदेशादित्यधिकरणेन संगतिं दर्शयन् उत्तराधिकरणम् अवतारयति भगवत् सवित्रमण्डल इति। तस्माद् उद्गीतः तस्मात् तु एव उद्गाता एतस्य ही गाता इति अन्तरादित्यविद्या विद्या प्रकरणगतवाक्येन उद्गात्रिकर्तृकाणाम् इन्द्रियादिविषयवस्तो वत् विषयस्तोत्राणां परमेश्वर विषयत्वोक्त्या परमेश्वरस्य इन्द्रादि आत्मत्वम् उपवर्णितम्। तत्रापि पुरापि अस्मिन् अन्तस्तद्धर्मोपदेशात् इत्यस्मिन् अधिकरणे इत्यस्मिन् अस्य सूत्रस्य व्याख्याने तत्र इन्द्रः तत्र परमेश्वर हिरण्यगर्भस्यैव जगत्कर्तृत्वं परमेश्वरस्य अविनाभावात् परमेश्वर अभेदात् हिरण्यगर्भस्य जगत्कर्तृत्वम् एवं इहापि प्राणस्तथानुगमात् इन्द्रादीनामपि परमेश्वर अभेदेनैव परमैश्वर्यत्वम्। तत्सिद्धेन परमेश्वरात्मक हेतुना इंद्रादीनां स्वतो मुक्त्यर्थम मुख्यर्थम अनुपास्यानां स्वतो मुक्त्यर्थम परमेश्वरात्मकत्व हेते इंद्रादीनां परमेश्वर तत्र मोक्षार्थम तो न भवति उपासना इंद्रादीनां भवति वा इंद्रस्य मोक्षार्थम उपास्यत्वं न प्रसिद्धं क्वापि शास्त्रे प्राणस्य किन्तु प्रसिद्धम्। आत्मयाजी तु कुरुते अनेन मे प्राणः संस्क्रियेदिति विजानन् विद्वान् भवतेनातिवादी प्राणो ब्रह्म कं ब्रह्म खं ब्रह्म इत्यादिभिः बहुभिः प्राणस्य अर्थात् प्राणवाचकस्य परमेश्वरस्य अन्यतमत्वं यत् परमेश्वरत्वं उपास्यत्वं वा शास्त्रसम्मतं केवलम् इन्द्रस्य तस्यापि मोक्षे पर्यवसेयत्वात् एव उपास्यत्वं किन्तु इंद्रस्य एवं नास्ति। तत् संस्थो अमृतत्वमेति तत्संस्थो अमृतत्वमेति तन्निष्ठस्य मोक्षोपदेशात् तस्मिन् सूत्रेपि
ब्रह्मस्वस्थो अमृतत्वमेति। तो ब्रह्मस्वस्थस्य एव अमृतत्वं यद्वा मोक्षः श्रुतिषु प्रसिद्धम् इन्द्रोपास्ति इन्द्रादीनाम् उपासनया मोक्षः न भवति। स्वतो मुक्त्यर्थम् अनुपास्यानां तदर्थम् उपास्यत्वश्रवणम् उपपद्यत इति हेतुहेतुमद्भाव संगतिः। तो इन्द्रादीनां येषां मुक्त्यर्थम् उपास्यत्वं भवति तेषां परम्परया समर्पकत्वेन हेतुहेतुमद्भावः इन्द्रादीनां भवति। स्तोत्रीयाणाम् इन्द्रादि महिमप्रतिपादिनीनां ऋचां तदात्मभूतपरमेश्वरपर्यन्तत्वं तथा इन्द्र उपासना श्रुतीनां विषयश्रुतीनामपि उपपाद्यत इति दृष्टान्तसङ्गतिः वा अत्र विवक्षिता। वैकल्पे द्वितीया युक्तिः अत्र दृष्टान्तसङ्गतिः वर्तते यत्र इन्द्रादि उपासनानां विषयश्रुतीनामपि उपपाद्यत। दृष्टान्तसङ्गतिः वा अत्र विवक्षिता प्रतर्दनादि आख्यायिकानाम् आख्यायिकादीनां परमेश्वरी तात्पर्यसंवर्धनेन अपि अनेन अधिकरणेन उक्तप्रयोजनम् आनुषङ्गिकं सिद्ध्यति तावता प्रतिपादयितुं तुमुन् प्रत्ययः। ये तुमुन् प्रत्ययः को वर्तते प्रतिपादयितुं तुमुन् प्रत्ययः ये भाष्ये वर्तते। प्रतिपादयितुं तदन्येषां तदात्मकतया तदन्येषाम् उपास्यत्वं नान्यथा नान्यथा नाम तादात्म्यम् अन्तरेण तादात्म्यं विना अन्येषाम् उपास्यत्वम् अत्र निषिध्यते और तदात्मकतया तदन्येषाम् उपास्यत्वं नान्यस्य नान्यथा इति प्रतिपादयितुम् इदमधिकरणम् आरभ्यते। तो अत्र इदम् अधिकरणम् अस्मिन् तुमुन् प्रत्ययस्य अर्थः प्रतिपादयितुं सिद्ध्यति तात्पर्यसमर्थन अर्थेन अपि अनेन अधिकरणेन उक्तप्रयोजनम् आनुषङ्गिकं सिद्ध्यति। तावता उक्तप्रयोजनं मोक्षार्थं मुक्त्यर्थम् उपास्यत्वम् अंजसैव सिद्ध्यति और तादात्म्येन इति प्रतिपादयितुं तुमुन् प्रत्ययः प्राणस्तथानुगमाः प्रतर्दनोह दैवो दासी इति इन्द्रस्य प्रियं धामम् उपजगाम इत्यारभ्य वरं वृणीष्व उक्तयतः त्वमेव वरं वृणीष्व यं त्वं मनुष्याय हिततमं मन्यस इति प्रतर्दनेन उक्तस्य इन्द्रस्य वचनमिदं श्रूयते प्राणोऽस्मीति। प्राणोऽस्मि प्रज्ञात्मा। तत्र त्वाष्टवधादीनाम् इन्द्रलिङ्गानाम् आनन्दादीनां परमेश्वरलिङ्गानां च बलाबलानवधारणात् संशयं वा अत्र प्राणशब्दस्य ये एकवारं पुरा अस्माभिः विचारितं तथा पुनः विचार्यते। ननु प्राणशब्दश्रवणान् मुख्यप्राणो वा इति सन्देहकोटिः प्रदर्शनीय कि आशंक्याः प्राणशब्द प्राणोऽस्मीति सामानाधिकरण्येन प्राणस्य अन्यविशेषणत्वप्रतीतेः प्राणः प्राधान्येन उपास्यतया प्रतिपाद्यत इति सन्देहो नावतरति, किन्तु प्राणोऽस्मीति वचनेन समानाधिकरण्येन इन्द्रः स्वयं प्राणात्मकत्वेन आत्मानं यथा प्रतिपादयति तत्समानाधिकरण्येन तत् स्वीकार्यम्। अर्थात् प्राणस्य एव मुख्यं परमेश्वरत्वम् इति बुद्ध्या तदितराणाम् अपि उपास्यत्वे बाधा नास्ति। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने। ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घनस्वात्म परमार्थावभासि। किंचित् एकः श्लोकः स्य चिद्घनचन्द्रिकायाः अध्येष्यामः। कथं समयः वर्तते? इदानीं 15 फलानि अवशिष्टानि।
जी स्वामी चरण। ओम पौर्णमासी शशधर इव यः प्रस्फुरन्निस्तरङ्गं चिद्व्योमस्फारनाद ऋषिभिसरलसत् बिन्दुवक्त्रोर्मिमालम् आद्यस्पन्दस्वरूपी प्रथयति सकृदोङ्कारशून्यक्रियादृक् दन्तास्योऽयं हठात्वः प्रदहतु दुरितं शक्तिजन्मा गणेशः। शंभुरश्मि विषय ज्ञानमम्ब समपूर्ण चित्पयो ज्ञानमम्ब समपूर्ण चित्पयो राशि लंबिलहरी त्वमुच्यसे राशिलंबि लहरी तमुच्यसे तद्विमर्श तदुपरि तदुपाश्रित क्रमः तद विमर्श तदुपाश्रित क्रम ध्वंसमूर्ति शतमूर्धमण्डला हंसमूर्ति शतमूर्धमंडला। यस्माभिः पदसंगति विचारिता किंचित सावशेषः आसीत्। तो पदक्रम उपाश्रित क्रम ध्वंस मूर्ति ही मूर्ति शतम एक शत तत्र शतम इति आनन्त्यवाच्यं शत नाम असंख्याः असंख्याकाः यद्वा एकैकायाः मूर्तिम् एकशत सृष्टि सृष्टि संपादयित्री द्वितीया स्थितिकारिणी चतुर्थी पंच तत्र संहारकारिणी एवं शतशः कृत्वा उत्पाद विनाशशीलं यद्ज्ञानं तस्य शतशः मूर्तिशतम् ऊर्ध्वमण्डला मूर्ति शत संख्याकानां मूर्तीनाम् ऊर्ध्वं मण्डलम् ऊर्ध्वं मण्डलम् मण्डलम् इति पदेन आगमे सूर्यमण्डलं चन्द्रमण्डलं तृतीयम् अग्निवर्ण्यमण्डलम् एतेषां ग्रहणं भवति। येषामपि उपरि ऊर्ध्वमण्डलम् उपरि ऊर्ध्वं नाम उपरि यः मण्डलं तद्भवति तडिल्लेखात्तनवीम् इति श्लोकेन भगवता शङ्कराचार्येण प्रतिपादितं। तडिल्लेखात्तनवीं तपनशशिकोटिद्युतिधरां तव कलां निषण्णां षण्णामप्युपरि कमलानां तव कलां महापदमाटव्यां हृदितमलमायेन मनसा महान्तः पश्यन्तो ददति परमाहलादलहरी। ये सहस्रारे षण्णामपि कमलां षण्णाम् अर्थात् आज्ञाचक्रात् अपि उपरि आज्ञाचक्रः षष्ठः चक्रः आज्ञाचक्रं भवति तस्मादपि उपरि अर्थात् सहस्रारे यन्मण्डलं भगवत्या यन्मण्डलं तद् ऊर्ध्वमण्डला। हे अम्ब ज्ञानं त्वं शब्दादिविषयग्राही उत्पाद विनाशशीलं यद्ज्ञानं यद्ज्ञानं तद्रूपा त्वं समपूर्णचित्पयोधि राशि लंबिलहरी समपूर्णं शांतो यः शिवात्मकः चित्पयो राशि। यावत् तत्र तरंगायमानः तरंगाः सशिक्षोन्मेषादि तरंगाः न जायन्ति तावत् भवन्ति तावत् भवति समपूर्णचित्पयोः पयोधिराशि शांत निस्तरंगः समुद्रवत् भवति स्वप्रकाशात्मा शिवः। तस्मिन् विश्वशिक्षादि उन्मेषः तस्य सशिक्षोन्मेषे सति तस्मिन् स एव तरंगायमानः। तो शक्ति ही शिवरूप समपूर्ण चित्त चैतन्य रूप पयोराशि समुद्रस्य लहरीभूता तरंगाः भवन्ति शक्त्यात्मिका। तस्मिन् लंबिनी लहरी तस्मिन् लंबिनी तम आश्रित्य या लहर्यः ऊर्मयः यद्वा तरंगाः तासाम् उत्पाद विनाशशीलत्वेन अनवस्थितत्वात् लहरीत्वारूपः। लहरी इति भवति चञ्चलायमाना लहर्यः। तो अतएव उत्पाद विनाशशीलत्वात् तस्मिन् तरंगायमाना तरंगाः उत्तिष्ठन्ति पुनः तत्र प्रविलीयन्ते। तो एवं चित्पयो राशेः तरंगाणां पार्थक्यं न भवति। चित्पयो राशेः तत्र जलादि आकाशादि संयोगेन यथा बुदबुदाः भवन्ति तथैव वायुसंयोगेन तरंगाः जायन्ते। एवं आगमविद्भिः लहरीत्वारोपः शक्ति तरंगेषु उच्यते। स्पष्टम्? जी स्वामी चरण। जी हाँ।
तद्विमर्श तदुपादिक तदुपाश्रित क्रमध्वंस मूर्ति ततम तस्य चित्पयोरात् विमर्श उपाश्रित क्रमध्वंस मूर्ति शतम क्रमः उत्पत्ति लय संहार इत्यादि क्रमः यत्र ध्वस्तं स्यात् यत्र नावशिष्यते अक्रमः यत्र भवति तुरीयादि अवस्थायां अनाख्य दशायां यत्र अक्रमः भवति तत्र भवत्याः चित्पयोराशेः सम्बन्धी शक्तिपरिणामविशेषो विमर्शः यच्च तं विमर्शं स्वकारणत्वेन उपाश्रितोः क्रमध्वंसयोः सर्गप्रलययोरनुकूलं तत्त्वमूर्धमण्डल तत्त्वातीतं भवति तत्त्वमूर्धमण्डल सर्गप्रलययो ऊर्ध्वम् उपरि प्रलयेभ्यः अतीता या भगवत्याः अवस्थितिः ऊर्ध्वम् उपरि कारणत्वेन प्राक् मण्डलं स्थानं यस्याः सा ऊर्ध्वमण्डला इति उच्यते तत्र द्वितीयान्तं सम्बुद्ध्यन्तं वर्तते जगतस्थितिकाले विमर्शात्मक बुद्धिरूपायाः शक्तिः या तत्तद्भावाकारा चिदात्मक शिवसम्बन्धात् भामयी वृत्तिः तत्र प्रकाश भामयी प्रकाशात्मिका वृत्तिः सा एव चिद्रूपं शिवं पुरस्कृत्य चिदुपादानकत्वेन चिदात्मकं विश्वम् अवभासयति इति इमम् आगमार्थं मातृस्तुतिमुखेन व्यनक्ति स्त्यायमान शिवचन्द्रिसा चित्रसात्मकं स्त्यायमान शिवचिद्रसात्मकम् भाववृन्दमधिरुह्य भामयी भाववृन्दमधिरुह्य भामयी खानिलाग्निजलभूमिभासिनी निलाग्निजलभूमिभासिनी चम्बुतप्रभृतिजिम्बसे शिवे सम्भूता प्रभृतिजिम्बसे शिवे स्त्यानं भवति आश्यानम् अर्थात् स्थूलतां प्राप्तः शिवचिदरसात्मकं शिवचिदरसः काठिन्यं प्राप्तः आश्यानतां प्राप्तः स्त्या नाम स्थैर्यं प्राप्तः काठिन्यं प्राप्त चिदरसः रसे द्रवत्वं भवति तदैव तस्य आश्यानं काठिन्यं प्राप्य भाववृन्दमधिरुह्य भामयी भामयी प्रकाशात्मिका भगवती भाववृन्दम ये भूसत्तायां यत्किमपि भाववृन्दम यत्किमपि ससत्तात्मक यत्किमपि उपरि भाव्यमानं भाववृन्दम अग्रे वक्ष्यमाण पृथिव्यादि पंचभूतात्मकं यत् भाववृन्दम तम अधिरूह्य शंभुतः शंभुम आरभ्य प्रभृति अर्थात शिव पर्यंतम ये शंभुत प्रवृत्ति अत्र यद्यपि खानिलाग्निजल भूमि भासिनी तत्र केवलं पंचानाम् एवत्र उल्लेखः वर्तते किन्तु शंभुत प्रवृत्ति इत्यनेन शंभुं शिवादिधरण्यन्त अन्तस्य प्रपञ्चस्य विग्रहणं शक्यते शंभुत प्रवृत्ति जिरंभसे शिवे शिवस्य हे शिवे शंभुम् आरभ्य शिवम् आरभ्य शिव अविनाभावः पुरा प्रोक्तं शिवेन शंभुम् आरभ्य पृथिवीपर्यन्तं यद्भाववृन्दं तम् अधिरूह्य तम् अत्र केवलं व्याप्यव्यापकभावः अत्र नास्ति तत्तत् रूपेण भगवती स्वयं बिभ्रति गुणात्मकेन तत्र पंच भाववृन्द यद्वा कलारूपेण भूमौ निवृत्तिरुदिता पयसित प्रतिष्ठा विद्यानले मरुति शांतिरतीत शांति व्योम्नीति या किल कला कलयन्ति विश्वं तासां विदूरतरमं पदं त्वदीय तो तासां विदूरतरम भवत्या पदम और भवती शंभुम् आरभ्य पृथ्वी पर्यन्तानां क्षित्यन्तानां भाववृन्दान् अधिरूह्य अधिष्ठाय भामयी स्वप्रकाशात्मना तान् बिभर्ति नो चेत् अत्र पृथिव्यादीनां तत्तद्गुणानां पृथिव्यादीनां पृथ्वेः काठिन्यं जलस्य द्रवत्वं वर्णेः उष्मा त्वं चेतनासि पुरुषे पवने वनत्वं त्वं स्वादुतासि सलिले शिखिनी त्वम् उष्मा अर्थात ये
भामयी येषां गुणत्वेन तान् अधिष्ठाय येषां पंचमहाभूतानां तत्तत् गुणात्मकत्वेन एतेषां भानं भवति। निस्सारमेतदखिलं त्वदृते यदि स्यात्। त्वया अधिष्ठिता यतो हि त्वं सम्मुतप्रवृत्ति धरण्यन्तं विजृम्भसे जृम्भसे अर्थात प्रथां प्राप्नोति तर्ह्येव एतेषां पृथिव्यादि पृथिवी अप तेज वायु आकाशादीनां तत्तत् तत्तत् स्वभावत्वं तत् भवति सिद्ध्यति। तो शिवचिदरसात्मकं स्त्यायमानम्। तो ये शिवचिदरसात्मकः द्रवात्मकः रसः काठिन्यं प्राप्य तत्र भवति पृथ्वीपर्यन्तानां भगवत्या एव तावत् ये एतावता विलासः भवति। स्त्यायमान शिवचिदरसात्मकं भाववृन्दमधिरुह्य चिदरसात्मकं भाववृन्दं चिदरसात्मकं भाववृन्दं स्त्यायमानं गुडपिण्डस्यैव मधुरतां न मुञ्चन्ति। यथा शिवः गुडपिण्डस्य ये तरलं ये किं भवति राव इति पदवाच्यं किञ्चित् आश्यानतां किञ्चित् तत्र भवति काठिन्यं ततोपि कठिनं भवति गुडपिण्डं ततोपि कठिनतरं भवति श्रीखण्ड मिश्री नागरखण्ड इत्यादीनि इत्यादिकं। तो तेन उत्तरोत्तरं स्त्यायमानं यथा इक्षुखण्डम् आरभ्य और गुडपिण्डपर्यन्तानां माधुर्यं यथावत् वर्तते माधुर्यं तत्र न व्यभिचरति। एवं शिवचिदरसस्य चिदरसात्मकस्य शिवस्य भामय्या भवत्याः तत्र तत्तत् स्वभावत्वं न मुञ्चति। अर्थात सर्व प्रकाशात्मा शिव एव पृथिव्यादि रूपं धारयेत्। ते शैवागमिकानां ये ये रहस्यं वर्तते। पृथिव्यादि तर्ह्येव शिवः तत्र चिदरसात्मके चिदरसात्मकस्य भाववृन्दम् अधिरुह्य भामयी भगवती यद्वा संविदशक्ति न स्यात् चेत् तत्र घटादीनां यद्भवति घटस्य अपि मम विवेकः यज्जन्यते मम जलाहरणं मम कृत्यं न तु भवन कर्म न तु भवन निर्माणादिकम् इति घटे न भवितव्यम्। अतएव पृथिव्यादि शिवादि धरण्यन्तं भाववृन्दं मदिरुह्य भामयी प्रकाशात्मिका संवित संवित रूपिणी भगवती शंभुतः शंभुम् आरभ्य पृथ्वी पर्यन्तं भूमिभासिनी भूमि पर्यन्तं एतेषां नो चेत् एतेषां क्वचिदपि प्रतीतिरेव न स्यात् भानं न स्यात्। तो शंभुतः प्रवृत्तिजम्बसे शिवे हे शिवे भामयी स्वच्छत्वेन शिवात्मक चिदप्रतिबिंब ग्रहणात् प्रकाशमयी विमर्शात्मक बुद्धिवृत्ति रूपा। अत्र प्रकाशमयी बुद्धिवृत्ति रूपा अत्र बुद्धि नाम अध्यवसा इति पर्यायत्वेन विमर्शात्मक नो चेत् विमर्श एव विमर्श तत्र बुद्धितत्त्वस्य अत्र बुद्धेः तत्त्वात्मकत्वं शैवागमिकैः बहु आर्भट्याः सांख्यादिमतं निरस्य योगादिमतं निरस्य व्याकरणमतम् अपि निरस्य एभ्यो बुद्धिः इति तत्त्वम् एव इति प्रतिपाद्यते। बुद्धिवृत्तिरूपा त्वम् और अन्यत्र बुद्धिवृत्तयः सन्ति। शैवपरिभाषायां बुद्धिवृत्तयः षष्ट्यधिका भवन्ति। षष्ट्यधिकाः बुद्धिवृत्तयः भवन्ति। तो ता विमर्शात्मक बुद्धिवृत्तिरूपा त्वं स्त्यायमान शिवचिद्रसात्मकं स्त्यायमानो विषयरूपतां प्राप्य घनीभवत्। घनीभावः स्त्यानं भवति घनीभावः। घनीभवन् यः शिवात्मकः चिद्रस चिदानन्दः तदात्मकं तदुपादानगत्वेन तद्रूपं भाववृन्तं खानिलाग्निजलभौम्यादिपदार्थजातम् अधिरुह्य तत्तदाकार तदाकारताप्रत्य तेन सह संयुज्य खानिलाग्निजलभूमि भासिनी येषां पृथिवी अप तेज वायु आकाश इत्यादीनां भानं भवति गुणत्वेन। जलभूम्यादि पदार्थ जातम् अधिरुह्य
तदाकारतापत्या तेन तत्तदाकारतामापन्ना। ये अंतर्यामी ब्राह्मण यदा अंतर्यामी ब्राह्मण या पृथिव्याम अंतरे संचलन यह पृथिवीं वेद यां पृथिवी न वेद इत्यादि रूपेण अग्नि पंचमहाभूतानां भूम्यादीनां खानिलादीनां प्रकाशकत्वं भवति और एभ्यः स्वयं भवत्याः भवतीं एभ्यः प्रकाशितुं न शक्यते। तो तादृशी त्वं सम्भूत प्रवृत्ति शिवादि धरण्यन्तं यत्किमपि विश्वजातं तत्सर्वं चिद्रूपं पुरस्कृत्य जन्मसे जगदवभाससे व्याप्रियसे तत्र जगद्व्यापारे प्रवृत्ता भवति स्थापनादौ यद्वा अवभासते तत्र भारूप इत्यनेन स्वप्रकाशात्मक शिव अविनाभावात् शक्त्याः अपि प्रकाशमानत्वं भवत्येव। शक्तिरेव स्पन्दक्रमेण स्फारीभूता विमर्शात्मकबुद्धिरूपेण परिणता। तत्र विमर्श एव बुद्धि इत्येव वक्तव्यं। परिणता उपनिषद आगमादि गुरूपदेश सहकारेण चिदात्मक शिव विषयकतत्व तत्तद्वर्णानुविद्ध वृत्तिरूपताम् आप्नोति। शिवात्मकं चिदगगनम् अज्ञानरूपम् आवरणापनयनेन विषयीकरोति इति हि आगमस्थितिः। स्पन्दक्रमेण स्फारीभूता स्पन्दरूपेण सर्वं व्याप्नोति। स्पन्द विमर्शात्मक बुद्धिरूपेण परिणता स्पन्दरूपेण शक्तिः स्पन्दाकारा भवति। तत्र स्पन्दनं नाम सशिक्षोन्मेषः। तेन स्पन्दक्रमेण स्फारी भवति विस्तारं प्राप्नोति विस्तीर्यते और विमर्शात्मक बुद्धि रूपेण परिणता उपनिषदागमादि रूप उपदेश सहकारेण अहमर्थ पर्यवसायिनी अपि भवति। तो चिदात्मक शिव विषयक तत्तद वर्णानुविद्ध वृत्ति रूपताम् आप्नोति। चिदात्मक शिव विषयक तत्तद वर्णानुविद्ध शब्दानुविद्ध इति सविकल्पे विमर्शे सविकल्प विमर्शे शब्दानुविद्धत्वम् इति पूर्वम् एकस्मिन् श्लोके प्रतिपादितम्। वृत्तिरूपताम् आप्नुवति शिवात्मकं चिदगगनम् अज्ञानरूपावरणम् अपनयनेन विषयीकरोति। शिवात्मकं शिवात्मके चिदगगने अज्ञानरूपावरणस्य अपनयनं कृत्वा शिवं स्वात्मा भेदेन प्रत्यभिज्ञापयति। अयमेव विमर्शः। तत्र विमर्शात्मकबुद्धिः कश्चित् विशेषः न भवति इति हि आगमस्थितिः। वृत्तिरूपस्य प्रत्ययस्य वर्णपदादि अनुविद्धत्वं च अन्यत्रापि युक्तं न सोऽस्ति प्रत्ययो लोके यः शब्दानुगमादरिते अनुविद्धमिवं ज्ञानं सर्वं शब्देन भासते। इमम् आगतम् आगतं तत्र आगमं नाम आगतं किं शिववक्त्रात् निर्गतं गिरिजानने विष्णु सम्मतं यच्च तत्र इमम् आगमम् आगतम् आगमशास्त्र परंपरया यो अर्थः प्राप्यते तन्मुखेन मात्रस्तुतिमुखेन तम् आगमरहस्यं विशदीकरो। स्फारतावक विमर्श पावक भ्राम्यमाण घनसार भात्मिकाः निर्माण घनसार भास्मिक पंचदिव्यकुल बीज विग्रह दिव्य कुल पेज त्वत्तिशोम शिवचिन्नभ प्रदा तत्पिशो अम्ब शिव चिन्नवा प्रदा। एवं चिन्नभ प्रदा चिद नभसि चिदाकारे चिदगगने अवस्थितिः यथा स्यात्। चित् गगने चैत्य वर्ज्य चिदाकार चिन्मयत्वेन चिद्रूपेण या अवस्थितिर्भवति सा अवस्थितिः भगवत्या सम्पाद्यते। तत्त्विषोः त्वत् रश्मयः प्रकाशात्मकं विग्रहं यद्वा त्वत्त्विषः विमर्शात्मक बुद्धिरूपाया त्विषः वृत्तयः त्विट सदृश्यो वृत्तयः प्रकाशात्मिका वृत्तयः
ताभिः शिव चिद्गगने चिदम्बरे साधकः अवस्थाप्यते। अर्थात शिवस्य गगनाकारस्य चिद चिद चिन् चिद चिदाकाशाकारस्य चिदाकाशात्मकस्य शिवस्य स्वात्मा भेदेन प्रत्यभिज्ञापनम् एव भवति चिन्नभस्य आदानं चिन्नभस्य दानं। तो तत् कथं भवति? स्फारतावक विमर्श पावक स्फारता स्फारता तव तावकीनं ये तावक विमर्श पावकेन तस्य विमर्शस्य विमर्श भर्गस्य विमर्शशिखायाः यदानीं स्फारः भवति तस्य यदा यथा प्रसरः भवति भ्राम्यमाण घनसारभात्मिका भ्राम्यमाण घनसारः आश्यानतां यद्वा स्थौल्यं घनाकारतां यत् प्राप्यते घनसारभात्मिका घनसार रूपतया यस्य यः प्रकाशमानाः भ्राजमानाः पंचदिव्यकुलबीजविग्रह पंचकुलवर्गरूप पंचाशत् तत्र पंचदिव्यकुलबीजविग्रह तत्र पंचकुल पंचवर्गात्मकः पंचवर्गात्मकं यद्विग्रह वर्गरूपाणि पंचवर्ग तत्र का च ट त प एक कादिमान्त्य यत् पंचवर्गाः सन्ति पंचवर्णाः तादृशं विग्रहं यस्याः तथा भूता तत्र कादय काश्मीरकानां मते कादया पृथिव्यादयः भवन्ति अथाद्यातिथया प्रोक्ता स्वराबिन्द्यवसानगाः ककारः पृथिवी भवति अस्मदादीनां क्रमे ककारः भवति शक्तिः खकारः सदाशिवः गकारः ईश्वरः घकारः भवति शुद्धविद्या एवं क्रमेण भवति पंचानां व्यवस्था मकारपर्यन्तानां। तो तथा भूताः वर्गरूपाणि तत्र पंचाशद्वर्गरूपाणि बीजानि सर्वजगदुत्पादकानि अत्र बीज इति मन्त्रेण मातृकाक्षराणाम् एव तावत् ग्रहणं भवति। तोत्र केषाञ्चित् मते पंचदिव्यकुलबीजविग्रहः पंचब्रह्म इति प्रतिपादका तत्पुरुष ईशान वामदेव सत्योजात अघोर तेषां पंचबीजाक्षराणि भवन्ति। पंचबीजाक्षराणि तत्र पंच रुद्रपञ्चकं भवति स्थूलतरं शतरुद्रीयं भवति अतीव स्थूलं कलेवरं भगवतः तस्मादपि सूक्ष्मं कलेवरं भवति पंचब्रह्मात्मकं पंचब्रह्मात्मकं पंचाक्षरं नकार मकार शिकार वाकार यकार पंचात्मकं तदनन्तरम् अकार उकार मकार अर्धहिन्दु और नादात्मकं पंचाक्षरात् अपि सूक्ष्मतरं स्वरूपं भवति ततोपि सूक्ष्मतरं पंचबीजाक्षराणि भवन्ति। तो तत्र रमा इत्यादि पंचबीजाक्षराणि एतेषामपि अत्र संकेतः शक्यते। पंचदिव्यकुलबीजविग्रहः त्वत्तिषोऽम्ब शिवचिन्नभप्रदायिभ्य एव किं ब्रह्मा विष्णु रुद्र ईश्वर सदाशिव इत्यादि विग्रहं धारयित्वा एतेषां रश्मयः भवन्ति। दश रश्मयः ब्रह्मणः हिरण्यगर्भस्य दश विष्णोः दश रुद्रस्य चत्वारः ईश्वरस्य षोडश रश्मयः सदाशिवस्य त्वत्तिषो अम्ब एभ्यः शिव चिन्नवसि शिवनभसि अवस्थितिर्भवति साधकस्य एभ्यः आभिः तत्र प्राप्यते। यथा वैदिकानां भवति तत्पुरुषो अमानवः त येनान् ब्रह्म गमयति एवमेव इहापि त्वत्तिषः पंचदिव्यकुलबीजविग्रह तव रश्मयः शिवचिन्नभसि साधकं योगिनम् अवस्थापयत्। शोभनम् जी स्वामी चरण। अस्य व्याख्या श्वः क्रियते। पंचचक्रतनुरेष जृम्भते पंचचक्रतनुएष जृम्भति निर्विकल्प शिवबोध सत्फलः निर्विकल्प शिवबोध सत्फलः पंचसुक्रममहीरुह शिवे पंचसूक्रममहीरुह शिवे अन्मरीचिषु निरस्तवैभवम् उन्मरीचिषु निरस्तवैभवम्। एवं
अस्य अस्याव्याख्यानं श्रावयति। ओम नमो हम पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानंदरूपाय शिवाय परमात्मने। ओम नमः शिवाय सततं पंचकृति विधायिने चिदानंद घनस्वात्म परमार्थावभासिने। ओम नमः शिवाय सततं पंचकृति विधायिने परमात्मा नारायण। ती अष्टमी श्वा भविष्यति परश्वा वा? अष्टमी परश्वः भवति श्वा वा? अनन्तरं वदामि। अच्छा जी, अच्छा नारायण। नारायण स्वामी जी महाराज। गुरु जी प्रणाम। कल ही है जी। हेलो, प्रणाम गुरु जी। हाँ आयुष्मान, कल ही है जी, कल। कल ये हाँ जी, तो अच्छा। कल जी 10 से 11 बजे खत्म हो जाएगी सप्तमी। तो और परसों जी 9 बजे तक ही है जी अष्टमी। प्रणाम गुरु जी।